ओम श्री गुरुभ्यो नमः। हरि ओम। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपवस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत नः शृण्वन्नोतिभिश्चेदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतु। गुरु ब्रह्मा गुरु विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। सदाशिवसमारम्भा शङ्कराचार्यमध्यमा अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्परा। ओम गणनाथ सरस्वती रविशुक्र बृहस्पति पंचैतांशं स्मरे नित्यं वेदवाणीं प्रवर्तये। ओम ब्रह्माजज्ञानं प्रथमं पुरस्ताद्विषीमतः सुरुचो वेन आवह सबुध्निया उपमा अस्य विष्ठा सतः सयोनिमसतश्च विवः। ओम श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरिः ओम। अथ अथर्ववेदस्य कृमीनाशनसुक्तम्। ओम उद्यन्ना आदित्यः कृमिन् हन्तु निम्रोचन् हन्तु रश्मिभिः ये अन्तः कृमायोगपि विश्वरूपं चतुरक्षं कृमिं सारङ्गमर्जुनम् शृणाम्यस्य वृष्टिरपि वृश्चामि यच्छिराः अत्रिवद्वः कृमयो हन्मिकण्ववज्जामदग्निवद अगस्त्यस्य ब्रह्मणा सम्पीनस्य मिहं कृमीन हतो राजा कृमीणामुदैषास्थपतिर्हतः हतो हतमा आता कृमिर्हतभ्राता हतस्वसा हताशो अस्य वेशसो हतासः परिवेशसः अथो ये क्षुल्लका इव सर्वे ते कृमायो हताः प्रते शृणामि शृङ्गेयाभ्यां विदुदायसि भिनद्मि ते कुसुम्भं यक्ष्मे कुसुम्भं यस्ते विशदानाः। अथ अथर्ववेदस्य यक्ष्मविवर्हणं सूक्तम्। ओम अक्षिभ्यान्ते नासिकाभ्यां कर्णाभ्यां सुबुकादधि यक्ष्मं शीर्षण्यं मस्तिष्का जिह्वाया विब्रूहामि ते ग्रीवाभ्यस्त उष्णिहाभ्यः कीकसाभ्यो अनूक्यात् यक्ष्मं दोषण्या अवंसाभ्यां बाहुभ्यां विब्रूहामि ते हृदयात्ते परिक्लोम्नो हलीक्ष्णात् पार्श्वाभ्यां यक्ष्मं मतस्नाभ्यां प्लीढो यक्नस्ते विब्रूहामसि आन्त्रेभ्यस्ते गुदाभ्योपनिष्ठोरुदरातति यक्ष्मं कुक्षिभ्यां प्लासेर्नाभ्यां विब्रूहामि ते ऊरुभ्यान्ते अष्टिवद्भ्यां पार्ष्णिभ्यां प्रपदाभ्यां यक्ष्मं वसद्या श्रोणिभ्यां भासादम्भंसासो विब्रूहामि ते अस्थिभ्यस्ते मज्जभ्यस्नाभ्यो धमनिभ्यः यक्ष्मं पाणिभ्यामङ्गुलिभ्यो नखेभ्यो विब्रूहामि ते अंगे अंगे लोम्नि लोम्नि यस्ते पर्वाणि पर्वणि यक्ष्मं तजुष्यन्ते भयं कश्यपस्य विबर्हेण विश्वञ्चं विब्रूहामसि यईशे पशुपतिः पशूनां चतुष्पदामुतयो द्विपदां निष्क्रीतसयज्ञं भागमे एतुरायस्पोषा यजमानं सजन्तां प्रमुञ्जन्तो भुवनस्य रेतो गातुं धत्त यजमानाय देवा उपाग्रूतं ससमानं यतस्तात्र्यं देवानमप्येतु पाताः ये बध्यमानमनुबुद्ध्या नमस्य ये बध्यमानमनुदीध्या न अन्वेक्षन्तमनसा चक्षुषा च
अग्निष्टानग्रे प्रमोमोक्तु देवो विश्वकर्मा प्रजया सम्रराणः ये ग्राम्या पशवो विश्वरूपाभिरूपा सन्तो बहुधैकारूपा वायुष्ट्वानग्रे प्रमोमोक्तु देवः प्रजापतिः प्रजया सम्रराणः प्रजानन्तः प्रतिगृह्णन्तु पूर्वे प्राणमङ्गेभ्यः पर्याचरन्तम् दिवं गच्छ प्रतिष्ठा शरीरैः स्वर्गं याहि पतिभिर्देवयानैः हरिः ओम्।